शरैवर्विशेषखण्डेराय सूत्र श्रीशङ्करावतारोऽयं खण्डराजो महामती तस्मै महालशेषाय मणिमल्लारये नमः ऋषीणां अवतीर्य महीतले दैत्यननाशयस्तस्मै मणिमल्लारये नमः यो वेदमयमास्ताय महाश्वमपराजितं जघे दैत्यरिपुन्तस्मै मणिमल्लारये नमः पीतवस्त्रपरिधाना पीताभरणभूषितः त्रैलोक्यवन्दितस्तस्मै मणिमल्लारये नमः मार्गशीर्षे महामासे प्रत्यप्तं यदि महोत्सवः योभीष्टदोविभुस्तस्मै मणिमल्लारये नमः देवप्रतापमार्दण्डभैरवाशत्रुकुङ्कणः सर्वपत्तिहरस्तस्मै मणिमल्लारये नमः खण्डराजप्रसीद त्वं सर्वपत्तिमपाकुरु पाहि मां त्वं प्रभोतोभ्यं मणिमल्लारये नमः मनसा वाचा ये पराधा मया कृताः तान् चमस्वप्रभोतोभ्यं मणिमल्लारये नमः खण्डराजस्तुतिमिमां त्रिसन्ध्यं य पठे द्विजा सर्वान् कामान् सहत्वेय शिवलोके महीयते